प्रजास्ताभिः ये देवाभिर्येकादशस्थकल्यामध्येनादशस्ता सुरलोभिनैकादशस्थये देवाभिर्यमिनन्तु सद्भवनामगृहेदास्यान्तेनाभिस्ताहाग्रहाजिन्वयज्ञमतिमभिसवनापाभिस्मत्वाम् पाभिषन्वम् पाभेन्द्रियेभ्यस्ताभेदेभ्यः एवं च प्रयस्य धनिनो भजन्तो इमम् रुद्रा पृथिवीम् च शकन्ते एकादशासो विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्म संसार बन्धग्नं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी सनोवतु जयला षड्गाम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सकृतीभवे श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी सनोवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं
सर्वरक्षाकरं वन्दे स्मर्तृगामी समोऽवतु शरणागत दीनार्थ परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी समोऽवतु सर्वानर्थहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी समोऽवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी समोऽवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी समोऽवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी समोऽवतु जन्म संसारबन्धघ्नं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी समोऽवतु जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सकृतीमवे श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी समोऽवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी समोऽवतु शरणागत दीनार्थ परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी समोऽवतु सर्वानर्थहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी समोऽवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी समोऽवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी समोऽवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी समोऽवतु जन्म संसारबन्धघ्नं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी समोऽवतु जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सकृतीमवे श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी समोऽवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी समोऽवतु शरणागत दीनार्थ परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी समोऽवतु सर्वानर्थहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी समोऽवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी समोऽवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी समोऽवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी समोऽवतु जन्म संसारबन्धघ्नं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी वनस्पत्य भवेदिवेहि नानागन्धे सन्नितः आग्नेयं सर्वदेवानां धूमोयं प्रोक्षा प्रशंसा अमृतमः प्रार्थयामः पूर्णा द्रवदेवताभ्यो नमः नारिकेल खण्डसहित नैवेद्यं समर्पयामि ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा समानाय स्वाहा उदानाय स्वाहा परब्रह्मणे स्वाहा मళ్ళీ నీరు జరగండి సార్ मध्ये मध्ये पानीयं समर्पयामि उत्तरापूजं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि मुखे आचमनीयं समर्पयामि ताम्बूलं समर्पयामि नीराजनं
ओम अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः आनंद कर्पूर नीराजनं दर्शयामि नीराजनं शुद्धाचमनं समर्पयामि रक्षां धारयामि हर नमः पार्वतीपतये हर हर महादेव शंभो शंकर जय श्री रमारमण गोविंद गोविंद నమస్కారం చేసుకోండి అక్కడి నుంచి आनंद ఓం తత్పురుషాయ విద్మహే మహాసేనాయ ధీమహి తన్నో షణ్ముఖ ప్రచోదయాత్ స్వాహా ఓం తత్పురుషాయ విద్మహే మహాసేనాయ ధీమహి తన్నో షణ్ముఖ చెప్పండి పూర్ణాహుతి పూర్ణాహుతి ఉత్తమ ఉత్తమ జుహోతి జ్యోతి సర్వం వై సర్వం వై పూర్ణాహుతి పూర్ణాహుతి సర్వమేవ సర్వమేవ అవాప్నోతి అవాప్నోతి సర్వం వై సర్వం వై పూర్ణాహుతి పూర్ణాహుతి అస్యామేవ అస్యామేవ ప్రతిష్ఠతే మధ్యలో పెట్టేసి ఓం పూర్ణాహుతి ముహూర్తస్థ ముహూర్తస్తు ముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణాం ఆచ్ఛున్నతి ఆనుకూలిత ఫలసిద్ధిరస్తు సప్తహోత్ర సప్తధాత్ర జంతే పూలేసేయండి సప్తహోత్ర సప్తధాత్ర జంతే రాప్న కృతేన స్వాహ